अथ एकोनषष्टितमोऽध्यायः राजोवाच यताहतो भगवता भौमो येन चता स्त्रियः निरुद्धाये तदा चक्ष्व विक्रमं शार्गधन्वनः श्रीशुक उवाच इन्द्रेण हृतछत्रेण कृतकुण्डलबन्धुना कृतामराद्रिस्थानेन ज्ञापितो भौमचेष्टितं सभार्यो गरुडारूढः प्राग्ज्योतिषपुरं ययौ गिरिदुर्गैः शस्त्रदुर्गैः जलाग्न्यनिलदुर्गमं मुरपाशायुतैर्घोरैः दृढैः सर्वत आवृतं गदया निर्बिभेदाद्रीन् शस्त्रदुर्गाणि जायकैः चक्रेणाग्निं जलं वायुं मुरपाशांस्तथासिना शङ्कनादेन यन्त्राणि हृदयानि मनस्विनां प्राकारं गदया गुर्व्या निर्बिभेदगदाधरः पाञ्चजन्यध्वनिं श्रुत्वा युगान्ताशनिभीषणं मुरशयान उत्तस्थौ दैत्यः पञ्चशिराजलात् त्रिशूलमुद्यम्य सुदुर्निरीक्षणो युगान्तसूर्यानलरोचिरुल्बणः ग्रसं स्त्रिलोकीमिव पञ्चभिर्मुखैः अभ्यद्रवत्तार्क्ष्यसुतं यतोरगः आविध्यशूलं तरसा गरुत्मते निरस्य वक्त्रैर्व्यनदत्स पञ्चभिः सरोदसी सर्वदिशोन्तरं महान् आपूरयन् अण्डकटाहमावृणोत् तदापतद्वै त्रिशिकं गरुत्मते हरिश्शराभ्याम् अभिनत्रिदौजसा मुखेषु तं चापि शरैरताडयत् तस्मै गदां सोऽपि रुषाव्यमुञ्चत तामापतन्तीं गदया गदां मृधे गदाग्रजो निर्बिबिदे सहस्रधा उद्यम्य बाहूनभिधावतोजितः शिरांसि चक्रेण जहारलीलया व्यसुः पपाताम्भसि कृत्तशीर्षो निकृत्तशृङ्गोद्रिरिवेन्द्रतेजसा तस्यात्मजः सप्त पितुर्वधातुराः प्रतिक्रियामर्षजुषः समुद्यताः ताम्रोऽन्तरिक्षश्रवणो विभावसुः वसुर्नभस्वानरुणश्च सप्तमः पीठं पुरस्कृत्य चमूपतिं मृधे भौमप्रयुक्ता निरगन्धृतायुधाः प्रायुञ्जता सद्य शरानसीन् गदाः शक्त्रिष्टिशूलान्यजिते ऋषोल्बणाः तच्छस्त्रकूटं भगवान् स्वमर्गणैः अमोघवीर्यस्तिलशश्चकर्तः तान् पीठमुख्याननयद्यमक्षयं निकृत्तशीर्षोरुभुजङ्ग्रिवर्मणः स्वानीकपानच्युतचक्रसायकैः तथा निरस्तान् नरकोधरासुतः निरीक्ष्य दुर्मर्शन आश्रवन्मदैः गजैः पयोधिप्रभवैर्निराक्रमत् दृष्ट्वा स भार्यं गरुडोपरिस्थितं सूर्योपरिष्टात् स तटिद्घनं यता कृष्णं स तस्मै व्यसृजच्छतग्नीं योधाश्च सर्वे युगपत्स्म विव्यदुः तद्भौमसैन्यं भगवान् गदग्रजो विचित्रवाजैर्निशितैः शिलीमुखैः निकृत्तबाहूरुशिरोद्रविग्रहं चकारदर्ह्येव हताश्वकुञ्जरं यानि योधैः प्रयुक्तानि शस्त्रास्त्राणि कुरुद्वः हरिस्तान्यच्छिन्नतीक्ष्णैः शरैरेकैकशस्त्रिभिः उह्यमानः सुपर्णेन पक्षाभ्यां निघ्नता गजान् गरुत्मता हन्यमानाः तुण्डपक्षणकैर्गजाः पुरमेवाविशन्नार्ता नरको युध्ययुध्यत दृष्ट्वा विद्रावितं सैन्यं गरुडेनार्दितं स्वकं तं भौमः प्राहरच्चक्त्या वज्रः प्रतिहतो यतः नाकम्पततया विद्धो मालाहत इव द्विपः शूलं भौमोच्युतं हन्तुम् आददे विततोद्यमः तद्विसर्गात् पूर्वमेव नरकस्य शिरोकरिः अपाहरद्गजस्तस्य चक्रेण क्षुरनेमिना सकुण्डलं चारुकिरीटभूषणं बभौ पृथिव्यां पतितं समुज्ज्वलत् हा हेति साध्वित्रिषयः सुरेश्वराः माल्यैर्मुकुन्दं विकिरन्त ईडिरे ततश्च भुः कृष्णमुपेत्य कुण्डले प्रतप्तजाम्बूनदरत्नभास्वरे स वै जयन्त्या वनमालयर्पयत् प्राचेतसं चत्रमतो महामणिं
अस्तौषीदत विश्वेशं देवी देववरार्चितं प्राञ्जलिः प्रणता राजन् भक्तिप्रवणया धिया भूमिरुवाच नमस्ते देवदेवेशा शङ्खचक्रगदाधरा भक्तेच्चोपात्तरूपाय परमात्मन् नमोऽस्तु ते नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये नमो भगवते तुभ्यं वासुदेवाय विष्णवे पुरुषायादिबीजाय पूर्णबोधाय ते नमः अजाय जनयित्रेस्य ब्रह्मणेऽनन्तशक्तये परावरात्मन् भूतात्मन् परमात्मन् नमोऽस्तु ते त्वं वै शुशृक्षूरज उत्कटं प्रभो तमो निरोधाय बिभर्ष्य संवृतः स्थानाय सत्त्वं जगतो जगत्पते कालः प्रधानं पुरुषो भवान् परः अहं पयो ज्योतिरथानिलो नभो मात्राणि देवा मन इन्द्रियाणि कर्ता महानित्यखिलं चराचरं त्वय्यद्वितीये भगवन्नयं भ्रमः तस्यात्मजोऽयं तव पादपङ्कजं भीतः प्रपन्नार्तिहरोपसादितः तत्पालयैनं कुरु हस्तपङ्कजं शिरस्य मुष्याखिलकल्मषापहम् श्रीशुक उवाच इति भूम्यार्तितो वाग्भिः भगवान् भक्तिनम्रया दत्त्वा भयं भौमगृहं प्राविशत् सकलर्धिमत् तत्र राजन्यकन्यानां षट्सहस्राधिकायुतं भौमाकृतानां विक्रम्य राजभ्यो ददृशे हरिः तं प्रविष्टं स्त्रियो वीक्ष्य नरवीरं विमोहिताः मनसा वव्रिरे भीष्टं पतिं दैवोपसादितं भूयात् पतिरयं मह्यं धाता तदनुमोदताम् इति सर्वाः पृथक्कृष्णे भावेन हृदयं ददुः ताः प्राहिणोद्वारवतीं सुमृष्टविरजोऽम्बराः नरयानैर्महाकोशान् रताश्वान् द्रविणं महत् ऐरावतकुलेभांश्च चतुर्दन्तांस्तरस्विनः पाण्डुरांश्च चतुष्षष्टिं प्रेषयामास केशवः गत्वा सुरेन्द्रभवनं दत्त्वादित्ये च कुण्डले पूजितस्त्रिदशेन्द्रेण सहेन्द्राण्या च सप्रियः चोदितो भार्ययोत्पाट्य पारिजातं गरुत्मती आरोप्य सेन्द्रान् विबुधान् निर्जित्योपानयत्पुरं स्थापितः सत्यभामाया गृहोद्यानोपशोभनः अन्वगुर्भ्रमरा स्वर्गात् तद्गन्धासवलम्पटाः यया च आनम्य किरीटकोटिभिः पादौ स्पृशन्नच्युतमर्थसाधनं सिद्धार्थये तेन विगृह्यते महान् अहो सुराणां च तमोऽधिगाढ्यताम् अतो मुहूर्त एकस्मिन् नानागारेषु ता स्त्रियः यथोपयेमे भगवान् तावद्रूपधरो व्ययः अतो मुहूर्त एकस्मिन् नानागारेषु ता स्त्रियः यथोपयेमे भगवान् तावद्रूपधरो व्ययः गृहेषु तासामनपाय्य तर्क्यकृत् निरस्तसाम्यातिशयेष्वस्थितः रे मे रमाभिर्निजकामसंप्लुतो यतेतरो गार्हकमेधिकांश्चरन् इत्थं रमापतिमवाप्य पतिं स्त्रियस्ताः ब्रह्मादयोऽपि न विदुः पदवीं यदीयां भेजुर्मुदा विरतमेधितयानुराग हासावलोकनवसङ्गमजल्पलज्जाः प्रत्युद्गमासनवरार्हणपादशौच ताम्बूलविश्रमणवीजनगन्धमाल्यैः केशप्रसारशयनस्नपनोपहार्यैः दासीशता अपि विभोः विदधुस्मदास्यम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पारिजातहरणनरकवधो नाम एकोनषष्टितमोऽध्यायः
श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविंदा गोविंदा प्रेमिकेन्द्र सद्गुरुणा